गुहा मूलदुर्गा परमेश्वरम् आवाहयामि स्वः मूलदुर्गा परमेश्वरम् आवाहयामि गोरसमूलदुर्गा परमेश्वरं दीपमध्ये आवाहयामि स्थापयामि पूजयामि। जलदुर्गाय नमः। भूः जलदुर्गा परमेश्वरम् आवाहयामि गुहा जलदुर्गा परमेश्वरम् आवाहयामि स्वः जलदुर्गा परमेश्वरम् आवाहयामि भूरजलदुर्गा परदीपमध्ये आवाहयामि स्थापयामि पूजयामि। अग्निदुर्गाय नमः। भूः अग्निदुर्गा परमेश्वरम् आवाहयामि गुहा अग्निदुर्गा परमेश्वरम् आवाहयामि स्वः अग्निदुर्गा परमेश्वरम् आवाहयामि भूरस अग्निदुर्गा परमेश्वरं दीपमध्ये आवाहयामि स्थापयामि पूजयामि। वनदुर्गाय नमः। भूः वनदुर्गा परमेश्वरम् आवाहयामि गुहा वनदुर्गा परमेश्वरम् आवाहयामि स्वः वनदुर्गा परमेश्वरम् आवाहयामि भूरस वनदुर्गा परमेश्वरं दीपमध्ये आवाहयामि स्थापयामि पूजयामि। जलदुर्गाय नमः। भूः जलदुर्गा परमेश्वरम् आवाहयामि गुहा जलदुर्गा परमेश्वरम् आवाहयामि स्वः जलदुर्गा परमेश्वरम् आवाहयामि भूरस जलदुर्गा परमेश्वरं दीपमध्ये आवाहयामि स्थापयामि पूजयामि। पञ्चदुर्गा परमेश्वरे नमः। लम्बृतात्मना गन्धं रूपयामि खम्माकाशत्मापुषं रूपयामि यं वायवात्मना धूपं न घ्रापयामि रं न ज्ञानादीपं दृढयामि वं नमृतात्मना नैवेद्यं कल्पयामि पञ्चोपचार पूजा समर्पयामि। पञ्चदुर्गा परमेश्वरे नमः। सर्वोपचार पूजा समर्पयामि। कलशार्चनाख्यं कर्मकरिषेरं सहस्रारमणं लक्ष्मीरस्य परिग्रहः कमलपोः सुमनोर्करात्मानतः पौत्रस्य भूषणस्य शेषशय्यामनः ब्रह्माण्डमन्दिरं सुरगणायस्य प्रभो सेवकाः सत्रैलोककुटुम्बमण्डला कुर्यार्थैर्मङ्गलम् गङ्गा सिन्धु सरस्वती यमुना गोदावरी नर्मदा कृष्णा भीमरत्नी च श्रीगण्डके गोमती कावेरी कमला प्रयागरिता नेत्रावलित्यादयः नद्यश्री हरिपादनिलवः कुर्वन्तु नो मङ्गलम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानामेव तत्त्वायामिति मन्त्रस्य षोडशेपवनत्रिशपो कलशमध्ये वरुणस्यावाहनविनियोगः। वरुणाय नमः। कलशमध्ये वरुणं नावाहयामि स्थापयामि पूजयामि। कलशस्य मुखे विष्णुकण्ठे रुद्रसमाशिताः मूले तत्र स्थितो ब्रह्म मध्ये मातृगणात्मताः कुक्षौ सागरसुरमे सप्तदिवसुन्दरं ऋग्वेदो सामवेदख्यदुर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बुशमाशिताः शान्तिः पुष्टिश्च गायत्री सावित्री च सरस्वती आयान्तु देवी पूजार्थं दुर्दक्षकारकाः सर्वे समुद्रसहिताः तीर्थानि जलदानदाः गंगे च यमुने चैव कृष्णे गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले अस्मिन् सन्धिं कुरु। गंगा भवने नमः। लम्बृतात्मना गन्धं पूर्वयामि खम्माकाशात्मापुषं पूर्वयामि यं वायवात्मना धूपं नाग्रापयामि रन्नघ्नात्मना दीपं दर्शयामि वं नमृतात्मना नैवेद्यं कल्पयामि पञ्चोपचार पूजा समर्पयामि। सीतं करषण्णां शुभ्रवर्णां त्रिनेत्रां करधृतकलशोद्युत्सत्फलाभित्तविष्टां विधिहरिहररूपां सिन्धुप्रजोडां भसीताश्रुतकुलं जाह्नवीं तन्मामि। गंगा भवने नमः। मनोविष्टप्रार्थनां पूर्वयामि। शङ्खपूजाख्यं कर्मऋषे ह्रीं पाञ्जन्याय नमः। शङ्खं चन्द्रार्कदैवत्यं मध्ये वरुणवेतं पृष्ठे प्रजापतिर्मेध अग्रे गङ्गा सरस्वतीं त्रैलोक्ये हरतीर्थानि वासुदेवस्याध्ययनं शङ्खे तिष्ठं विप्रेन्द्र तस्मात् शङ्खं प्रभुजेत। पवनाय नमः। पाञ्जन्याय नमः। पर्जन्याय नमः। अम्बुराजाय नमः। कम्बुराजाय नमः। पद्मबन्धवाय नमः। धवलाय नमः। निश्चलाय नमः। धृतकलाय नमः। ह्रीं पाञ्जन्याय नमः। पाञ्चजन्याय विद्महे पद्मगर्भादिमहे तन्नो शङ्ख प्रचोदयात्। लम्बृतात्मने गन्धं पूर्वयामि खम्माकाशत्मे पुषं पूर्वयामि यं वायवात्मने धूपं नाग्रापयामि रन्नघ्नात्मने दीपं दर्शयामि वं नमृतात्मने नैवेद्यं कल्पयामि पञ्चोपचार पूजा समर्पयामि। शङ्खं चन्द्रार्कदैवत्यं मध्ये वरुणदेवतं पृष्ठे प्रजापतिर्मेध अग्रे गङ्गा सरस्वतीं त्रैलोक्ये हरतीर्थानि वासुदेवस्याध्ययनं शङ्खे तिष्ठं विप्रेन्द्र तस्मात् शङ्खं प्रभुजेत। अपवित्रपित्रो वा सर्वावस्थां गतो विव यस्मरेत् पुण्डरीकाक्षवाक्याभ्यन्तरशिः पूजा द्रव्याणि प्रोक्षं कलशमध्ये स्वस्तिकमध्ये मण्डलमध्ये दीपमध्ये आधडक्कादिपीठपूजाख्यं कर्मऋषे गुं गुरुभ्यो नमः। गं गणपते नमः। आधडक्ये नमः। मूलप्रकृत्यै नमः। आदिकूर्माय नमः। अनन्ताय नमः। पृथिवे नमः। ब्रह्मणे नमः। वास्तपुरुषाय नमः। रत्नद्वीपाय नमः। कल्पवृक्षाय नमः। मणिमण्डलाय नमः। रत्नसिंहासनाय नमः। श्वेतछत्राय नमः। धर्माय नमः। ज्ञानाय नमः। वैराग्याय नमः। ऐश्वर्याय नमः। अधर्माय नमः। अज्ञानाय नमः। अवैराग्याय नमः। अनेश्वर्याय नमः। अव्यक्तमूलाय नमः। आनन्दकन्दाय नमः। बुद्धिनालाय नमः। पं पद्माय नमः। आकाशात्मे कर्णकाय नमः वायुवात्मे केसराय नमः अग्न्यात्मे दलाय नमः दलात्मे दलग्रवाय नमः पृथिवात्मे परिवेशाय नमः अम्मर्कमण्डलाय नमः पुंसमण्डलाय नमः वन्दिमण्डलाय नमः संसत्वाय नमः रं रसे नमः तं तमसे नमः मम मायाय नमः विं विद्याय नमः अम् आत्मने नमः अं मन्त्रात्मने नमः ह्रीं ज्ञानात्मने नमः महाकाले महालक्ष्मी महासरस्वती स्वरूपिणी दुर्गा परमेश्वरी पीठपूजां समर्पयामि। नवडक्तपूजाख्यं कर्मऋषे प्रभायै नमः मायायै नमः जयाय नमः सूक्ष्माय नमः विशुद्धाय नमः नन्दिन्यै नमः सुप्रभाय नमः विजयाय नमः सर्वसिद्धिप्रदायिन्यै नमः। ह्रीं नमो भगवत्यै सकलगुणशक्तियुक्तात्मकायै महाकाले महालक्ष्मी महासरस्वती स्वरूपिणी दुर्गा परमेश्वरे नमः। स्वर्णपीठं कल्पयामि। सात्मा संस्थामयं शुद्धं तामद्यो परमेश्वरे अरण्यामिशं दीपोद्यम् आवाहयामि। सश्रीकाय सपरिवारसहिताय सर्वालङ्कारभूषिताय महाकाले महालक्ष्मी महासरस्वती स्वरूपिणी दुर्गाय नमः। भगवती अत्रैव आगच्छ आगच्छ आवाहयामि। आवाहिता भवान् स्वागतं संस्थापयामि। संस्थापिता भवान् सन्निहिता भवान् सन्निरुद्धा भवान् सम्मुखा भवान् अवगुण्ठिता भवान् व्याप्ता भवान् सुप्रसन्ना भवाम्। कात्यायना विद्महे कन्याकुमार धीमहि तन्नो दुर्गे प्रचोदयात्। कात्यायना विद्महे कन्याकुमार धीमहि तन्नो दुर्गे प्रचोदयात्। कात्यायना विद्महे कन्याकुमार धीमहि तन्नो दुर्गे प्रचोदयात्। नारदर्षे गायत्रः श्री दुर्गा परमेश्वरी देवता ह्रां दुर्गा हृदयाय नमः। ह्रीं दुर्गा श्री स्वाहा ह्रूं दुर्गा शिखाढं ह्रीं दुर्गा कवचः ह्रौं दुर्गा नेत्राढं रः दुर्गास्त्राढं। ध्यानं नमो देवी महादेवी शिवाय सततं नमः। नमः प्रकृते भद्राय नियता प्रणतास्पदं शङ्खाजावशरभिन्नग्रामिग्मेत्रं शकलेवलसत्क्रीडं सिंहसितं सहस्रसिद्धनतान्तदुर्गां दूर्वां विभां दुरितवर्गहं नमामि। ह्रीं दुं दुर्गाय नमः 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 ह्रीं दुं दुर्गाय नमो नमः। सश्रीकाय सपरिवारसहिताय सर्वालङ्कारभूषिताय महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी दुर्गा परमेश्वरी नमः। पंचदीपमध्ये मण्डलमध्ये दुर्गाम् आवाहयामि स्थापयामि पूजयामि। स्वामिने अखिल सर्वेश्वरे यावत् पूजावसानकं तावत् त्वं प्रीतिभावेन दीपमध्ये स्वस्तिकमध्ये सन्निधिं कुरु। दुर्गाय नमः। लमृतात्मना गन्धं पूर्वयामि खम्माकाशत्मापुषं पूर्वयामि यं वायुरात्मना धूपं नाग्रापयामि ब्रह्मघ्नात्मना दीपं दर्शयामि वं नमृतात्मना नैवेद्यं कल्पयामि पञ्चोपचारपूजा समर्पयामि। अपवित्रमित्रो सर्वावस्थाङ्गलोभ्यां पुण्डरीकाक्षं समाख्याभ्यान्तरविजयं गंगा सिंधु सरस्वती यमुना गोदावरी नर्मदा कृष्णा भीमनदी भव्यो श्री गण्डकी गोमती कावेरी कमला प्रयागमितां नेत्रावती चादयः नद्यस्य हरिपादमिव कुर्वन्तु नो मङ्गलम्। दुर्गा परमेश्वरी नमः। प्राणोक्तमन्त्राभिषेकं समर्पयामि। ग्रहावे प्रतिष्ठा सूक्तं तत्प्रतिष्ठिततमया वाचा शंसव्यं तस्मै पशुङ्गवने नानाजीमषदे ग्रहाः पशूनां प्रतिष्ठा प्रतिष्ठा सुप्रतिष्ठमस्तु। गन्धद्वारे गन्धं समर्पयामि। नापूजाख्यं गणमनुषे श्रीदेव्यै नमः अमृतोद्भवाय नमः कमलाशक्त्यै नमः सर्वसौन्दर्ये नमः विष्णुभक्त्यै नमः देवदेवताय नमः शार्ङ्गिण्यै नमः हरिवल्लभाय नमः सर्वसहिताय नमः श्रीदुर्गापरमेश्वरे नमः। नापूजां समर्पयामि। अथ कल्पोक्तपूजाख्यं गणमनुषे दुर्गां भगवतीं ध्यायन् मूलमन्त्रादेवतां वाणी लक्ष्मी महादेवीं महामाया विचिन्तयेत् महिषग्निं दशभुजं कुमारीं सिंहवाहिनीं दानवांस्तजन्ती च सर्वकामादुघां शिवं दुर्गायै नमः। ध्यायामि ध्यानं समर्पयामि। वाक् दुर्गादिरूपेण विश्वमावतिष्ठते आवाहयां त्वां देवी सम्यक् सन्निहिता भवान् श्रीदुर्गा परमेश्वरे नमः। आवाहयामि आवाहनं समर्पयामि। भद्रकाले नमस्तेऽस्तु भक्तानां ईप्सितार्थे स्वर्णसिंहासनं चारुतं प्रेरितं रक्षितं श्रीदुर्गा परमेश्वरे नमः। सिंहासनं समर्पयामि। भद्रकाले नमस्तेऽस्तु भक्तानां ईप्सितार्थे सर्वसिंहासनं चरितं दुर्गा परमेश्वरे नमः। सिंहासनं समर्पयामि। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते कृताञ्जलिपूर्वकं स्वागतं कल्पयाम्यहं श्रीदुर्गा परमेश्वरी नमः। स्वागतं समर्पयामि। महालक्ष्मी महामाये महाविद्यास्वरूपिणी अर्घ्यपाद्यादं देवी ग्रहण परमेश्वरी दुर्गा परमेश्वरी नमः। अर्घ्यं पाद्यम् आचमनानि समर्पयामि। दूर्वाङ्कुरासमायुक्तं गन्धादिसुमनोहरं मधुवर्कमया दत्तं नारायणी नमोस्तुते। श्री दुर्गा परमेश्वरे नमः। मधुवर्कं समर्पयामि। स्नानं पञ्चां देवीं भद्रकाले जगन्मयीं भक्त्या निवेदितं तुभ्यं विश्वेश्वरी नमोस्तुते। श्री दुर्गा परमेश्वरे नमः। पञ्चामृतस्नानं समर्पयामि। शुद्धोदकं समायुक्तं गङ्गा सलिलमुत्तमं स्नानं ग्रहणदेवेशे भद्रकाले नमोस्तुते। श्री दुर्गा परमेश्वरे नमः। शुद्धोदकस्नानं समर्पयामि। वस्त्रं ग्रहणदेवेशे देवाङ्गा सदृशं नमं विश्वेश्वरी महामाये नारायणी नमोस्तुते। श्री दुर्गा परमेश्वरे नमः। वस्त्रं समर्पयामि। गोदावरी नमस्तुभ्यं सर्वाभीष्टप्रदाने सर्वलक्ष्यसम्भूते दुर्गा देवी नमोस्तुते। श्री दुर्गा परमेश्वरे नमः। कञ्चुकं समर्पयामि। तक्षकानन्तकर्कोटां नागयज्ञोपवीतने सर्वणज्यसूत्रं ते ददामि हरिवासने। श्री दुर्गा परमेश्वरे नमः। यज्ञोपवीतं समर्पयामि। नानारत्नविद्याद्यान् वलयां समनोहरान् अलङ्कारान् ग्रहणार्थं ममाभीष्टप्रदा भव। श्री दुर्गा परमेश्वरे नमः। आभरणानि समर्पयामि। गन्धं चन्दनसंयुक्तं कुङ्कुमाविष्टितं गृह्णीष्वादिवलोकेशे जगन्मार्ग नमोस्तुते। श्री दुर्गा परमेश्वरे नमः। गन्धं समर्पयामि। अक्षतां शुभदां देवी हरिद्राचूर्णमिश्रितान् प्रतिगृह्णीष्व कौमारे दुर्गा देवी नमोस्तुते। दुर्गा परमेश्वरे नमः। अक्षतां समर्पयामि। मालते बिल्वन्दार कुन्दलादिमिश्रितं पुष्पं ग्रहण देवेशे सर्वमङ्गला भव। शिवपत्नी शिवे देवे शिवभक्ते भयाभये द्रोणपुष्पमया दत्तं ग्रहण शिवदा भव। श्री दुर्गा परमेश्वरे नमः। पुष्पाणि समर्पयामि। अङ्गपूजाख्यं कर्मकृषे वाराह्ये नमः। पादौ पूजामि। चामुण्डाय नमः। जङ्घे पूजामि। माहेन्द्रे नमः। जानुने पूजामि। वागीश्वरे नमः। ऊरौ पूजामि। ब्राह्म्ये नमः। गुह्यं पूजामि। कालरात्रे नमः। कटिं पूजामि। जगन्मायाय नमः। नाभिं पूजामि। माहेश्वरे नमः। कुक्षं पूजामि। सरस्वत्यै नमः। हृदयं पूजामि। कात्यायन्यै नमः। कण्ठं पूजामि। शिवदूत्यै नमः। हस्तान् पूजयामि। नारसिंहे नमः। मुखं पूजामि। इन्द्राण्ये नमः। ॐ नासिकां पूजामि। सदाक्षे नमः। करुणां पूजामि। त्रिपुरहन्त्रे नमः। नेत्रत्रयं पूजामि। परमेश्वरे नमः। ललाटं पूजामि। शाकम्भे नमः। शिरः पूजामि। श्री दुर्गा परमेश्वरे नमः। अङ्गपूजां समर्पयामि। आवरणपूजाख्यं करोमि। ह्रां दुर्गायै हृदयाय नमः। ह्रीं दुर्गायै शिरसे नमः। ह्रं दुर्गायै शिखाय नमः। ह्रं दुर्गायै कवचाय नमः। ह्रौ दुर्गाय नेत्रत्रयाय नमः। ह्रा दुर्गाय अस्त्राय नमः। द्वितीयापूजाख्यं करोमि। जयाय नमः। विजयाय नमः। कीर्त्यै नमः। प्रीत्यै नमः। प्रभायै नमः। श्रद्धाय नमः। मेधाय नमः। सरस्वत्यै नमः। तृतीयापूजाख्यं करोमि। चक्राय नमः। शङ्खाय नमः। गदाय नमः। खड्गाय नमः। पाशाय नमः। अङ्कुशाय नमः। शराय नमः। धनुषे नमः। श्री दुर्गा परमेश्वरे नमः। चतुर्थापूजाख्यं करोमि। इन्द्रासुराधिपते नमः। अग्नितेजपते नमः। यमाधर्माधिपते नमः। निरते रक्षोधिपते नमः। वरुणाजलाधिपते नमः। वायव्यप्राणाधिपते नमः। सोमय नक्षत्राधिपते नमः। ईशानविद्याधिपते नमः। अनन्तनागाधिपते नमः। ब्रह्मणे लोकाधिपते नमः। श्री दुर्गा परमेश्वरे नमः। पञ्चापूजाख्यं कर्मकर्षे वज्राय नमः। शक्त्यै नमः। दण्डाय नमः। खड्गाय नमः। पाशाय नमः। अङ्कुशाय नमः। गदाय नमः। शूलाय नमः। श्री दुर्गा परमेश्वरे नमः। पूजां समर्पयामि। ॐ अत्र पूजाख्यं कर्मकर्षे श्रीवृक्षमुद्भूतं महादेवी प्रियं सदा बिल्वपत्रं प्रयच्छामि। पवित्रं ते सुरेश्वरे। श्री दुर्गा परमेश्वरे नमः। पत्रपूजां समर्पयामि। अतः अष्टभैरवपूजाख्यं कर्मकर्षे असिताङ्गभैरवाय नमः। क्रोधभैरवाय नमः। रुरुभैरवाय नमः। चण्डभैरवाय नमः। कपालभैरवाय नमः। खट्वाङ्गभैरवाय नमः। उन्मत्तभैरवाय नमः। भीषणभैरवाय नमः। दुर्गा परमेश्वरे नमः। भैरवपूजां समर्पयामि। अष्टोत्तराणां पूजाख्यं कर्मकर्षे अस्य श्री दुर्गाष्टोत्तरमहामन्त्रस्य नारदऋषेः गायत्रः श्री दुर्गा देवतां प्रकाशमध्यस्थितस्वरूपां वराभये सन्धनेत्रां सिन्धूराणकोमलाङ्गीं मायामयीं तत्त्वे नमामि। ह्रीं दुर्गाय नमः। दारिद्र्यशमन्ये नमः दुरितदग्ने नमः दुरासुदाय नमः लक्ष्मे नमः लज्जाय नमः महाविद्याय नमः श्रद्धाय नमः पुष्टे नमः स्वधाय नमः ध्रुवाय नमः महारात्रे नमः महामायाय नमः मेधाय नमः मात्रे नमः सरस्वत्यै नमः शिवाय नमः शशिधराय नमः शान्ताय नमः शाम्भव्ये नमः भूतिदायिने नमः तामसे नमः नियताय नमः नार्ये नमः काल्ये नमः नारायणे नमः कलाय नमः ब्राह्मे नमः वीणाधराय नमः वाण्ये नमः शारदाय नमः हंसवाहिने नमः त्रिशूलिन्ये नमः त्रिनेत्राय नमः ईशानाय नमः ईशानाय नमः त्रये नमः त्रेतमायाय नमः शुभाय नमः शङ्खिन्ये नमः चक्रिण्ये नमः घोराय नमः करालिन्ये नमः मालिन्ये नमः मत्ये नमः माहेश्वर्ये नमः महिष्वासाय नमः महिषक्त्ये नमः मधुव्रताय नमः मयूरवाहिन्ये नमः नीलाय नमः भारते नमः भास्वराम्बराय नमः पीताम्बरधराय नमः पीताय नमः कौमार्ये नमः पीवरस्तन्ये नमः रजन्ये नमः राधिन्ये नमः रक्ताय नमः गतिन्ये नमः घण्टिन्ये नमः प्रभाय नमः शुम्भग्ने नमः सुभगाय नमः सुप्रभे नमः निशुम्भ्रप्राणहारिण्ये नमः कामाक्षे नमः कामुकाय नमः कन्याय नमः रक्तबीजवाधिन्ये नमः सहस्रवदनाय नमः सन्ध्याय नमः साक्षिण्ये नमः शङ्कर्ये नमः वितये नमः भार्गव्ये नमः वारण्ये नमः विद्याय नमः धराय नमः धरासुरार्चिताय नमः गायत्रे नमः गायत्र्यै नमः गङ्गाय नमः दुर्गाय नमः गीतघनसनाय नमः छन्दोमायाय नमः मख्ये नमः छायाय नमः चार्वङ्गे नमः चन्द्रप्रियाय नमः जनन्ये नमः जाह्नव्ये नमः जाताय नमः शाम्भव्ये नमः हतराक्षसे नमः वल्लरे नमः वल्लभाय नमः वल्ये नमः वल्यलङ्कृतमध्यमाय नमः हरेरिक्ये नमः हयारूढाय नमः भूत्ये नमः हरिहरप्रियाय नमः वज्रहस्ताय नमः वरारोहाय नमः सरसिद्ध्यै नमः वरप्रदाय नमः श्रीदुर्गापरमेश्वरे नमः अष्टोत्तरं शतनामपूजां समर्पयामि। सश्रीकाय परिवारसहिताय दीपमध्यावाहित महादेव्ये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहनं समर्पयामि पादरविन्द्यं समर्पयामि अर्घ्यं समर्पयामि गन्धाक्षतपुष्पाणि समर्पयामि धूपं नाग्रापयामि अनत्प्रसत्पन्नः आग्रेसरदेवानां दीपोऽयं महादेव्ये नमः धूपं नाग्रापयामि। ज्योतिषुक्लस्य तेजस्य देवानां प्रिया प्रभाकरमहातेज दीपोऽयं प्रकृतम् ॐ भर्भवस्वः अपवित्रपवित्रो सर्वावस्थां गतान् यस्परेत् पुनरेकाक्षं प्रवाक्याभ्यां दर्शयन् ऋतं त्वा सत्येन वृषञ्जामि अन्तश्चरे भूतेषु गुहायं सर्वतोमुखः तं विज्ञः तं मुषट्कारः तं विष्णुप्रः सश्रीकैश्वरीवारसहिताय महादेवी नमः नैवेद्यर्थे त्रिमधुरमहानैवेद्यं निवेदयामि। अमृतोपस्तर्मशयामि स्वाहा प्राणाय स्वाहा प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा देवेभ्यः स्वाहा सश्रीकाय सपरिवारसहिताय दीपमध्यावायित महादेवे नैवेद्यर्थे त्रिमधुरमहानैवेद्यं निवेदयामि। ह्रीं दुं दुर्गाय नमः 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 ह्रीं दुं दुर्गाय नमो नमः महादेवी नमः। मध्ये मध्ये पानीयं समर्पयामि हस्तप्रक्षालनं समर्पयामि गण्डूषं समर्पयामि मुण्डिन्ये नमः नीर्मनिश्रेण घण्टानादं कुर्यात् मङ्गलाराधना। ईशान्याय नमः क्रीणमिहि महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनः भवन्तु। सश्रीकाये सपरिवारसहिताय महादेव्यै नमः पुराणोक्तमङ्गलनीराजनं समर्पयामि। दीपप्रतिष्ठापनपूर्वकदीपमध्ये यावच्छक्तिध्यान आवाहनादि समस्त षोडशोत्तर पूजा कर्मकरणे भगवती माङ्गल्यमूर्तिः दुर्गा परमेश्वरी प्रियतां श्री जगदाम्बार्पणमस्तु। एवं गुणविशेषविशिष्टायं शुभपण्डितो माङ्गल्यमूर्तिः श्रीमन्मध्वाचार्याणं गतकमलमध्यनिवासी वासुदेव सङ्कर्षणं प्रद्युम्नानिरुद्धाचक्रमूर्त्यादि अनन्तवतारात्मक श्री माङ्गल्यमूर्ति श्री महाकाली महालक्ष्मी महासरस्वती सुखदुर्गा प्रविद्धर्थं यजमान सपरिवार सह कुटुम्बस्य क्षेमस्थैर्य वीर विजय आयुरारोग्य ऐश्वर्यर्थं दुर्गानुपूर्णानुग्रहेण भिषत्कारम् आरोग्यपूर्ण दीर्घायुष्यर्थं व्यवहारक्षेत्रे उद्योगक्षेत्रे यशः कीर्तिलाभपूर्वकं धनकनकस्मिन् गृहे धनकनकवस्तुवाहनादि अखण्ड सौभाग्यपूर्वकं दुर्गा परमेश्वर्याय अनुग्रहत्यर्थं दम्पत्योः मनोविषयत्यर्थं अद्यतनषट्टे दीपमध्ये आवाहित दुर्गा प्रीत्यर्थं दुर्गा मन्त्रेण पुष्पाञ्जलिं कर्म करिष्ये। गं गुरुभ्यो नमः गणपते नमः मनोविष्टप्रार्थनां समर्पयामि। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयभ्यस्त्राहि देवी दुर्गे देवे नमोऽस्तु। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयभ्यस्त्राहि देवी दुर्गे देवे नमोऽस्तु। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयभ्यस्त्राहि देवी दुर्गे देवे नमोऽस्तु। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयभ्यस्त्राहि देवी दुर्गे देवी नमोऽस्तुते। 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 सर्वस्वरूपे सर्वेशे। सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते सर्वस्वरूपे सर्वेषे सर्वशक्तिसमन्विते भयेभ्यः स्वाहिनो देवी दुर्गे देवी नमोस्तुते। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृतिभद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृतिभद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृतिभद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृतिभद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृतिभद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकटे भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकटे भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकटे भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये शिवायै सततं नमः। नमः प्रकृते भद्रायै नियता प्रणतास्पदाम्। ॐ नमो देव्ये महादेव्ये। शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। ओं नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राय नियता प्रणतास्पद। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। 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 सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके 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 शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि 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 नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। त्र्यम्बके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे। जय सर्वगते देवी कालरात्रे नमोऽस्तु। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतभयहारिणे जय सर्वगते देवी कालरात्रे नमोऽस्तुते। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता। सीदा। नमस्तस्यै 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 नमो नमः। ॐ या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। अस्य श्री दुर्गास्तोत्रमहामन्त्रस्य नारदऋषिः गायत्रन्दः श्रीदुर्गादेवता ह्रां हृदयाय नमः। ह्रीं शिरसे स्वाहा। ह्रूं शिखाय ह्रीं कवचः ह्रौं प्रकाशमध्य चिदस्तरोपामराभये सन्धतिं नेत्रां सिन्धूरन्तकोमलाङ्गी मायामीं तत्ते नमामि। दुर्गाप्रीत्यर्थं कुङ्कुमार्चनविनियोगः। ह्रीं दुर्गाय नमः। ह्रीं दुर्गा दारिद्र्यशमने दुरितदग्नेतुरासुरां लक्ष्मीर्लज्जा महाविद्या श्रद्धा पुष्टे सुधासुरां महारात्रे महामाया मेधा माता सरस्वती शिवा शशिधरा शान्ता शाम्भवी भूतिदायिनी तामसी नेता नारी काले नारायणी कला ब्राह्मी विणतरावाणी शारदा हंसवाहिनी त्रिशूले त्रिनेत्राणे शुभां शङ्खिनी चक्रिणी घोरां कराले मालिनी मतिं माहेश्वरी महेश्वासां महेशज्ञे मधुभृतां मयूरावाहिनी नीलां भारते भास्वराम्बरां पीताम्बरहरं पीतां कौमारी विवरस्तनीं रजनी राजनी रक्तां घटने खण्डिनी प्रभां शुम्भग्निशुभगा शुभ्रां शुम्भ्रप्राणहारणीं कामाक्षी कामकाकन्यां रक्तविजिन्वाधिनीं सहस्रवदना सन्ध्यां साक्षिणी शान्तरिद्धिं भार्गवीवरणा विद्यां धनाधनाकुलाच्युता गायत्री गायके गंगा दुर्गा गीता घनस्वना छंदो महिमी छाया चारवंगी चंदन प्रिया। जरणे जाह्नवी जाता हतने हराक्षते वल्लरि वल्लभावल्ले वल्यलङ्कनमध्यमां हरेति हयारूढां भूतिरो हरिहरप्रियां वज्रहस्तवरारोहां सर्वसिद्धिः प्रकीर्तितां वरविद्या तथा श्रीं दुर्गा देवेति कीर्तिता। सश्रीकाय सपरिवार सहिताय सर्वालंकार भूषिताय दुर्गा परमेश्वरे नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहनं समर्पयामि पादरविन्दोस्त्वादं समर्पयामि अर्घ्यं समर्पयामि मधुवर्कं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आभरणं समर्पयामि गन्धाक्षरपुष्पाणि समर्पयामि धूपम् आग्रापयामि वनप्रदत्तम गन्धाणधूपोत्तम नमो देवे महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्राणि यथा सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते प्रणतानं प्रसीदत्वं देवी विश्वाभिहरिणि त्रैलोक्यवासिनी लोकानामृतभव जयत्वं देवी चामुण्डे भूतभयहारिणि जय सर्वगते देवी कालरात्रि नमोऽस्तु ते। सश्रीकाय सपरिवार सहिताय सर्वालंकारभूषिताय महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी दुर्गा परमेश्वरी नमो नमः। वनत्रिलोत्तमगन्धारूपोत्तमः आग्रेसरदेवानां दीपोऽयं प्रयकृतं लोकेषु स्वच्छते च देवानां सुरं तथा महादेजा दीपोऽयं प्रयकृतं महादेवी मधुपम् आग्रापयामि ज्योतिषु स्वच्छते च देवानां सततं प्रियां तथा महादेजा दीपोऽयं प्रयकृतं दुर्गाय दीपं ओम भूर्भुवस्वः पवित्रो वा सर्वावस्थाङ्गतो यस्मरेत् पुण्डरीकाक्षं सवाक्याभ्यां ऋतं त्वा सत्येन परिषिच्यामि अन्तश्चरभूतेषु गुहायं सुरसोऽङ्कः तं विज्ञानं वषडकारं तं विष्णुप्रः सश्रीकायपरिवारसहितं महादेव्यै नमः। गुडपायस महानैवेद्यं निवेदयामि अमृतोपस्तर्मे स्वाहा। ॐ प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा, देवेभ्यः स्वाहा। सश्रीकायपरिवारसहितं महादेवी नैवेद्यं गुडपायस महानैवेद्यं निवेदयामि। महादेवीत्यर्थं तर्पणाख्यं कर्म करिष्ये। सर्वस्वरूपे सर्वेशे सर्वपुण्यते भयभ्यस्त्राहिनो दुर्गे देवी दुर्गं समर्पयामि। सर्वस्वरूपे सर्वेशे सर्वपुण्यते भयभ्यस्त्राहिनो देवी दुर्गे देवी दुर्गं समर्पयामि। सर्वस्वरूपे सर्वेशे सर्वपुण्यते भयभ्यस्त्राहिनो दुर्गे देवी समर्पयामि। सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तु दुर्गं समर्पयामि। सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो दुर्गे देवी समर्पयामि। सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तु समर्पयामि। सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तु दुर्गं समर्पयामि। सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तु दुर्गं समर्पयामि। सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो देवी दुर्गं समर्पयामि। सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो दुर्गं समर्पयामि। सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो दुर्गं समर्पयामि। नमो देवे महादेवे शिवाय सततं नमः। नमः प्रकृतिरुद्रनाथां समर्पयामि। सर्वस्वं सर्वं नमो देवी महादेवी शिवाय सततं नमः। नमः प्रकृतिभद्रानाथां समर्पयामि। ॐ नमो देवी महादेवी शिवाय सततं नमः। नमः प्रकृतिभद्रानाथां समर्पयामि। नमो देवी महादेवी शिवाय सततं नमः। नमः प्रकृतिभद्रानाथां समर्पयामि। ॐ नमो देवी महादेवी शिवाय सततं नमः। नमः प्रकृतिभद्रानाथां समर्पयामि। नमो देवी महादेवी शिवाय सततं नमः। नमः प्रकृतिभद्रानाथां समर्पयामि। नमो देवी महादेवी शिवाय सततं नमः। नमः प्रकृतिभद्रानाथां समर्पयामि। नमो देवी महादेवी शिवाय सततं नमः। नमः प्रकृतिनाथां समर्पयामि। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणं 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 समर्पयामि। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके। उपचारार्थं सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो देवी दुर्गे देवी नमस्ते दुर्गाय नमो नमो नमः। सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो देवी दुर्गे देवी नमस्ते दुर्गाय नमो नमः। सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो देवी दुर्गे देवी नमस्ते दुर्गाय नमो नमः। सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो देवी दुर्गे देवी नमस्ते दुर्गाय नमो नमः। सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो देवी दुर्गे देवी नमस्ते दुर्गाय नमो नमः। सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो देवी दुर्गे देवी नमस्ते दुर्गाय नमः। सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो देवी नमः। सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो देवी दुर्गे देवी नमो नमः। सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो देवी दुर्गे देवी नमो नमः। सर्वस्वरूपे सर्वेशे सर्वशक्तिमन्विते भयभ्यस्त्राहिनो देवी दुर्गे देवी नमो दुर्गाय नमो नमः। नमो देव्ये महादेवे शिवाय सततं नमः। नमः प्रकन्याता नमो नमः। नमो देवी महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्रान्याता प्रणवास्पद महादेवी नमो नमः। नमो देवी महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्रान्याता प्रणवास्पद महादेवी नमो नमः। नमो देवी महादेवी शिवाय सततं नमः। नमः प्रकृतिभद्रान्याता प्रणवास्पद दुर्गाय नमो नमः। नमो देवी महादेवी शिवाय सततं नमः। नमः प्रकृतिभद्रान्याता प्रणवास्पद दुर्गाय नमो नमः। नमो देवी महादेवी शिवाय सततं नमः। नमः प्रकृतिभद्रान्याता प्रणतास्पद दुर्गाय नमो नमः। नमो देवी महादेवी शिवाय सततं नमः। नमः प्रकृतिभद्रान्याता प्रणतास्पद दुर्गाय नमो देवी महादेवी शिवाय सततं नमः। सश्रीकाय परिवारसहित महादेवी नमः। मध्ये मध्ये पानीयं समर्पयामि, हस्तप्रक्षालयामि, गण्डूषं समर्पयामि। मुण्डिन्ये नमः। मुण्डिन्ये नमः। निर्माल्य श्रीकण्ठानादं कुर्यात्। लक्ष्मीरस्य परिग्रहः कमलभोः सोनर्गरत्नानवः पौत्रस्य विभूषणः सुरगुरोः शेषशय्यामः ब्रह्माण्डवरमन्दिरं सुरगणायस्य प्रभो सेवकाः सत्रैलोककुटुम्बमनवरापर्यार्थरे मङ्गलम्। ब्रह्मा वायुगिरीशरुणा देवेन्द्रकामो गुरुः चन्द्रासौ वरुणानो तेषु विघ्नेश्वरो नासत्यो निर्विघ्नदादयः सस्त्रैकाः सुरभङ्गवाः प्रतिदिनं कुर्वन्तु नो मङ्गलम्। विश्वामित्र पराशरर्व भृगो गस्त्यबलस्तकृतः श्रीमानत्रिमरीचितुत्तमः शक्तिर्वशिष्ठो वीराः माण्डव्यनोऽग्निबोधो भरस्राजाधस्तावदाः श्रीमद्विष्णुरमरुणा कुर्वन्तु नो मङ्गलम्। गङ्गा सिन्धु सरस्वती गोदावरी नर्मदा कृष्णा भीमरती श्रीगण्डके गोमते कावेरी कमलाप्रिया नेत्रावतीत्यादयः नद्यस्य हरिपादमिलवः कुर्वन्तु नो मङ्गलम्। आदित्यादि नवग्रह शुभकरा मेषादयो राशयोः नक्षत्राणि संयोगकाश्च तितस्तद्देवता सद्गणाः मासाभ्यर्थवदिवसा सन्ध्या तथा रात्रयः सर्वे स्थावरन्वान् प्रतिदिनं कुर्वन्तु नो मङ्गलम्। षष्ठीकाय परिवारसहित महादेवी ओम इदं भ्रमया देवी स्थापितं ते जगन्मयि तेन मे सुपरावाप्ते भवेति जन्मनि जन्मनि। महादेव्ये नमः नैवेद्यते नारिकेलखण्ड कदलीफल महानैवेद्य। देवताभ्यः परिपालयन्तां न्यायेन मार्गेण महिमहिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतो पर्जन्या पृथिवी सस्यशालिनी देशोऽयं क्षोभरहिताः सज्जनाः सन्त निर्भयाः। अपुत्राः पुत्रिणः सन्त पुत्रिणः सन्त पौत्रिणः अधना सदना सन्तु जीवन्तु शरदं शतम्। नमो देवे महादेवे शिवाय सततं नमः। नमः प्रकृतिभद्रा नियता प्रणतास्पदं सश्रीकाय सपरिवारसहिताय सर्वालङ्कारभूषिताय महाकाले महालक्ष्मी महासरस्वती स्वरूपिणी दुर्गा परमेश्वरे नमः। पुराणोक्तमङ्गलनीराजनं समर्पयामि। ओम यानि कानि च पापानि जन्मान्तरं कृतानि च तानि तानि विनश्यन्ते प्रदक्षिण्यं पदे पदे। पापोऽहं पापकर्महं पापात्मसंभवे त्राहि मां जगता सर्वे जगता भक्तवत्सले। अन्यतं शरणं नास्ति त्वमेव मम तस्मात् कर्णभावेन रक्ष रक्ष जगदीश्वरि दुर्गा परमेश्वरे नमः। नमस्कारं समर्पयामि। कात्यायना विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। कात्यायना विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। कात्यायन विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। दुर्गा परमेश्वरे नमः। प्रसन्नार्घ्यं समर्पयामि। सर्वस्य बुद्धिरूपेण जनस्य हर्षंसुदे स्वर्गापोर्गदेवी नारायणि नमोऽस्तुते। कला काष्ठादिरूपेण परिणामप्रदायिने विश्वसोप्रयुक्ते नारायणि नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। सृष्टिस्थितिविनाशानाय शक्तिभूते सनातने गुणाश्रये गुणमये नारायणि नमोऽस्तुते। शरणागतदीनार्थपरित्राणपरायणे सर्वस्यार्थे देवी नारायणि नमोऽस्तुते। हंसयुक्तिमानस्य ब्रह्मणि रूपधारिणे कौशाम्बाक्षरिके देवी नारायणि नमोऽस्तुते। त्रिशूलचन्द्रहितरे महावृषभवाहिने माहेश्वरी स्वरूपेण नारायणि नमोऽस्तुते। मयूरकुकुडवृते महाशक्तिधरे नखे कौमारी रूपसंस्थाने नारायणि नमोऽस्तुते। त्रिशूलचन्द्रहितरे महावृषभवाहिने माहेश्वरी स्वरूपेण नारायणि नमोऽस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। नमो देव्ये महादेवी शिवाय सततं नमः। नमः प्रकृतिभद्रा नियता प्रणतास्मताम्। ॐ सर्वस्वरूपे सर्वेश या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। सश्रीकाय सपरिवारसहिताय महादेव्यै नमः। नमस्कारं समर्पयामि। देवी सन्निधौ प्रार्थनाख्यं कर्मविषयं गुरुर्ब्रह्मा गुरुर्विष्णु गुरुसाक्षात् महेश्वरः गुरुरेव जगत्सर्वं तस्मै श्रीगुरवे नमः। गुं गुरुभ्यो नमः। नमिष्ट प्रार्थनां समर्पयामि। वक्रतुण्ड महाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। महागणपते नमिष्ट प्रार्थनां समर्पयामि। शङ्खर्यामशरभिन्नकरां शुकलेवलहत्क्रीडं सिंहस्थितं सहस्रसिद्धनतां दुर्गां दूर्वां दिभां दुर्गवर्गहरं नमामि। दुर्गा परमेश्वरे नमः। मनोमिष्ट प्रार्थनां समर्पयामि। ಸಂಸಾರದ ಕಲು ಕುಟುಂಬಸ್ಥೆಯರನ್ನ ಕಲು ಮಾತೋಡು ಸೇರೊಂದು ಏಕಮನಸ್ಸು ಜಗನ್ಮಾತರ ಸನ್ನಿಧಾನ ಕೈ ಮುಗಿದು ಪ್ರಾರ್ಥನಾ ಮತ್ತೊಂದು ಪೂಜಾ ಕಾಲೆ ದೇವ ಪ್ರಸನ್ನ ಪನ್ಪನೋಜಿ ಪಾತರಂಡು ದೇವರನ ಮಹಾಪೂಜೆದ ಪೊರ್ತು ಅವನಗ ದೇವರನ ಕಲು ಮಾತ ಪ್ರಸನ್ನ ಚಿತ್ತರಾದ ಉಪಯೋಗ ಅಂಚಿನ ಸಂದರ್ಭಗಳೊಂದೊಂದು ನಮ್ಮ ದಾದೊಂಜಿ ಇಷ್ಟಾರ್ಥವನ್ನ ಅವನು ಮಾತ ಮನಸ್ಸಿನ ನೇಕೆ ಮತ್ತೊಂದು ಒಂಜಿ ಸುತ್ತಿ ತಿರುಗಿದ ಅದೇ ಗಡ್ಡ ಪೂಜೆ ಅಂದ ಇಷ್ಟಾರ್ಥ ಫಲದಾಯಕ ನಮ್ಮ ಇಷ್ಟಾರ್ಥ ಮಾತ ದೇವರ ಅನುಗ್ರಹ ಮಾತು ಕೊಡ್ಪೇರ್ಗೆ ಅವನಾಗ ಪಾಂಡಿವೇತ ಕುಟುಂಬಸ್ಥೆಯನ್ನ ಒಂದು ತರವಾದ ಇಲ್ಲಕ್ಕೆ ಯೋಗ ಭಾಗ್ಯನೆ ಆ ದೇವರ ಇನ್ನಿತ ಶುಭ ದಿವಸ ಅನುಗ್ರಹ ಮಾತು ಕೊಡ್ತೇನೆ. ಅವರಿಗೆ ಮೇಲ್ಕಾಲಕ್ಕೆ ಕುಟುಂಬಸ್ಥೆಯ ಮಾತ ಬೋಡ ನಂಚಿನ ಆಯುಷ್ಯ ಆರೋಗ್ಯ ಮಾತಾ ದೇವಿ ಅನುಗ್ರಹ ಮತ್ತು ಗುರುಡು ನಿಖಲ ಇಷ್ಟಾರ್ಥ ಮಾತ ಕೈಗೂಡಾದ ಗುರುಡು మన ಉದ್ದೇಶದ್ದಾರ ಇನಿತ ಶುಭ ದಿವಸಡು ಗೋಧೂಳಿ ಗುರುಡು ತಂತಿರ್ತಾರ ನೇತೃತ್ವಡು ಮತ್ತೆ ನಂಚಿನ ದುರ್ಗಾ ನಮಸ್ಕಾರ ಪೂಜೆ ಐತಂಗವಾದ ಮಂತ್ರಮೂಲಕವಾದ ಸಪರಿವಾರ ಸಹಿತವಾದ ಆ ಮಹಾಕಾಳಿ ಮಹಾಲಕ್ಷ್ಮಿ ಮಹಾಸರಸ್ವತಿ ರೂಪ್ಯಾದಿತ್ಯನ ಜಗನ್ಮಾತನೆ ಪಂಚದೀಪ ಮಧ್ಯೋಡು ಸ್ವಸ್ತಿಕ ಮಧ್ಯೋಡು ಮಂಡಲ ಮಧ್ಯೋಡು ಆವಾಹನ ಮತ್ತದು ಮತ್ತಿನಂಚಿನ ಪೂಜೆಯನ್ನು ಮಾತ ಆ ದೇವಿ ಸಂತೋಷುಡು ಸ್ವೀಕಾರ ಮಂತ್ರುಡು ವಿಶೇಷವಾದ ಪೂರ್ವಡು ಮಹಾದೇವಿ ರಾಕ್ಷಸೇನ ಸಂಹಾರಗೋಸ್ಕರ ಮೂಜಿ ಅವತಾರ ದೇದಾಳು ಮಹಾಕಾಳಿ ಬನ್ಪುನ ಅವತಾರ ಮಹಾಲಕ್ಷ್ಮೀ ಬನ್ಪುನ ಅವತಾರ ಮಹಾಸರಸ್ವತಿ ಬನ್ಪುನಂಚಿನ ಅವತಾರ. ಆ ಕಾಳಿ ಸ್ವರೂಪಡಿತ್ತಿನಂಚಿನ ಮಹಾದೇವಿನ ದೀಪ ಮೂಲಕ ಪೂಜೆ ಮಾಡ್ತದೆ ಮಂತ್ರದ ಅರ್ಚನೆ ಮತ್ತಂದಾಂಡ ನಂಗೆ ದಾದ ಪರತೊಂದು ಕೇಂದ್ರ ಐತದ ಕಾಲಡು ರಾಕ್ಷಸರನ್ನ ವಿದ್ಯೆರ್ನಾಂಡ ನಮ್ಮ ದೇಹದ ಕೆಲವು ಮಾತ ರಾಕ್ಷಸಿ ಪ್ರವೃತ್ತಿ ಮಾತ ಪರ ಸಾಧ್ಯ ತಗೊಂಡು ಅವ್ರ ಮಾತ ಆ ಮಹಾಕಾಳಿ ನಿಗ್ರಹ ಮತ್ತು ಕೊರ್ಪಳಿಗೆ ಅಂಜನೆ ಮಾ ರತ್ನೇ ಸ್ವರೂಪ ಮಹಾಲಕ್ಷ್ಮಿಯ ಸ್ವರೂಪ ಆ ಲಕ್ಷ್ಮೀ ಸ್ವರೂಪ ಜಗನ್ಮಾತೇನು ಪಂಚದೀಪ ಮಧ್ಯೆ ಪೂಜೆ ಮತ್ತು ಯಥಾಶಕ್ತಿ ಅನ್ನ ಮಂತ್ರದ ಅರ್ಚನೆ ಮತ್ತಂದಾಂಡ ಇತರ ಕಾಲಡು ಕಾಸಿ ಜಿಂದಾಂಡ ವಾ ಕೆಲಸಗಳ ದಾನ ಪರ ಸಾಧ್ಯ ಅವನ ಅಂಚಿನ ಸಾತ್ವಿಕ ಸಂಪತ್ತು ಕಾಸು ಸಂಪತ್ತು ಬರಡು ಅಂದಾಂಡ ಆ ಮಹಾಲಕ್ಷ್ಮಿನ ಅನುಗ್ರಹ ತಂದಾಂಡ ಅವು ಮಾತಾ ಬರ ಸಾಧ್ಯತೆ ಅವನ ಅಂಚಿನ ಮಹಾಲಕ್ಷ್ಮಿ ಪೂಜೆ ಮತ್ತಂದಾಂಡ ನಮ್ಮ ಮಲ್ಪನಂಚಿನ ವ್ಯವಹಾರ ಕ್ಷೇತ್ರಗಳು ಸಾತ್ವಿಕವಾದ ಆ ಸಂಪತ್ತು ಮಾತ ಪ್ರಾಪ್ತಿಯವರ ಸಾಧ್ಯತೆ ಅಂಚನೆ ಮೂಜಿನ ಅವತಾರ ಮಹಾ ಸರಸ್ವತಿನ ಅವತಾರ ಸರಸ್ವತಿ ರೂಪಿಯಾದ ಜಗನ್ಮಾತೇನ ಪಂಚದೀಪ ಮಧ್ಯೆ ಆವಾಹನ ಮತ್ತೆ ದದಾಶಕ್ತಿ ಪುಷ್ಪಾಂಜಲಿ ಮತ್ತೊಂದಾಂಡ ನಂಗೆ ದಾರ ಪಾಲದ ಕುತ್ಕೊಂಡ ಮನುಷ್ಯಗೆ ಕಾಸು ಬತ್ತಿ ಮೆಟ್ಟಿಗೆ ಆಗ ಅಹಂಕಾರ ಬರ್ಪು ದುರಹಂಕಾರ ಬರ್ಪಡು ಅವು ಬರನ್ನ ಪೊರ್ಲುಡು ಜೀವನ ಬರ್ಪಡು ನನ್ನ ಬುದ್ಧಿ ಸರಿಯಾದ ಬೋಡು ಅವನ ಬುದ್ಧಿಶಕ್ತಿ ದೇವತೆಯ ಕೇಳ ಸರಸ್ವತಿ ಅಂಚಿನ ಸರಸ್ವತಿ ಪೂಜೆ ಮತ್ತೊಂದಾಂಡ ಎಡ್ಡ ಜ್ಞಾನಶಕ್ತಿ ಬುದ್ಧಿಶಕ್ತಿ ಮಾತ ಪ್ರಾಪ್ತಿಯಾದ ಸಾಧ್ಯತೆ ಕಂಚ ಮೂಜಿ ಸ್ವರೂಪಡಿ ಜಗನ್ಮಾತೇನು ಈ ಚಾವಡಿ ಆ ದೀಪ ಮಧ್ಯೆ ಆಹ್ವಾನ ಮತ್ತದ ಆ ಪುಷ್ಪಾಂಜಲಿ ಮಾತ ಮತ್ತಲ ಕಾಂಡೆ ಮತ್ತೆ ಪೂಜೆನ ಆ ದೇವಿ ಸಂತೋಷ ಸ್ವೀಕಾರ ಮತ್ತೊಂದು ದುರ್ಗಾ ದಾರಿದ್ರ ಶಮನಿಂದ ದುರ್ಗೆನ ಅನುಗ್ರಹ ಇತ್ತಂದಾಂಡ ನಂಕ ಬರ್ಪ ದಾದೊಂಜಿ ದುಃಖ ದಾರಿದ್ರ್ಯನುಂಡ ಅವನು ಮಾತ ಪರಿಹಾರ ಮತ್ತು ಕೊರ್ಪೊಳಗೆ ದಯ ಬಂದ ಆನೆಗೆ ಸಾವಿರತ್ತೆಣ್ಮ ಪುದರುಂಡು ಐಟ್ ಒಂಜಿ ಪುದರಾದ ಕಂಡ ಜಗನ್ಮಾತ್ರಾಯೇ ನಮೋ ನಮಃ ಅಂದ ಇಡೀ ಜಗತ್ತಿಗೆ ಮಾತೃ ಸ್ವರೂಪ ಅಂದ ಆನೆ ಕೊಂಡಾಡ್ಬೇಕು ಅವನಿಗೆ ಎಂಚ ಜೋಗ್ಲೆ ಕಷ್ಟ ಬರ್ತಂದ ಅಪ್ಪ ಬಾರ್ ಬರ್ಪ ಅವೇ ರೀತಿಯ ಆಲಿಗೆ ದಮಯ ಪಾಡಂದಾಂಡ ಆಲಿಗೆ ಶರಣು ಹೊಂದಂದಾಂಡ ನಂಕ ಬರ್ಪ ದಾದೊಂಜಿ ದುಃಖ ದಾರಿದ್ರ್ಯನುಂಡ ಅವನು ಮಾತ ಪರಿಹಾರ ಮತ್ತು ಕೊರ್ಪೊಳಗೆ ಅವನಿಗೆ ಆ ದೇವಿನ ಅನುಗ್ರಹ ತಿಕ್ಕೊಳ್ಳುವಂಥ ದಾರ ಕುಟುಂಬಸ್ಥೇರ್ನ ಮಾತುಗಳು ಯಥಾಶಕ್ತಿ ಯಥಾಭಕ್ತಿ ಇರ್ತಾವರ ಆ ಪೂಜೆ ಮತ್ತಲ ಕಾಂಡೆ ಮತ್ತೆ ನಂಚಿನ ಪೂಜೆನೆ ಆ ದೇವಿ ಸಂತೋಷ ಸ್ವೀಕಾರ ಮತ್ತೊಂದು ಎಲ್ಲ ದೈವದ ಕೆಲಸ ಮಾತ ಮಲ್ಪರಲ್ಲವರು ಅವನು ಪುರುಷರು ಮಲ್ಪ ಹಾಕೊಂಡು ಮೇಲ್ಕಾಳು ನಮ್ಮಿನ ಸಂಸಾರ ಕೊಪ್ಪದಾದೊಂಜಿ ಆಪತ್ತಲು ಕಷ್ಟಲು ದುಃಖಲು ಭೇಕಲು ಗಂಡಾಂತರಲು ಉಂಡ ಅವನು ಮಾತ ಪರಿಹಾರ ಮತ್ಕೊಡ್ದು ದೇವರ ಅನುಗ್ರಹ ಆಧಾರ ಮಾತೆಲ್ಲ ಮಲ್ಪನಂಚಿನ ಉದ್ಯೋಗಗಳು ವ್ಯವಹಾರ ಕ್ಷೇತ್ರಗಳು ಜೋಗುಲು ಮಲ್ಪನ ವಿದ್ಯಾರ್ಥಿಗಳು ಭವಿಷ್ಯತ್ತೊಡೆ ಯಶಸ್ಸನ್ನು ಶ್ರೇಯಸ್ಸಿನ ಮಾತೇರು ಅನುಗ್ರಹ ಮತ್ಕೊಡ್ದು ಅಂಚನೆ ಮನುಷ್ಯ ಮಾತ್ರ ಎನ್ನಕ್ಲು ಮಾತಿನಂಚಿನ ಪೂಜೆಡು ಅಂಚನೆ ಮಾತಿನಂಚಿನ ಅಲಂಕಾರುಡು ಪಣ್ಣಂಚಿನ ಮಂತ್ರಡು ನಿಖಿಲ್ ಮಂತ್ರನಂಚಿನ ಭಕ್ತಿ ಅನೇಕ ವ್ಯತ್ಯಾಸ ಏರುಪೇರು ಕೊಂದು ಕೊರತೆ ಮಾತು ಅವನು ಮಾತು ಬಿಡು ಬದುದು ಮದ್ದಿನಂಚಿನ ಸೇವೆನ ಸಂತೋಷ ಸ್ವೀಕಾರ ಮತ್ತೊಂದು ಜತ್ತಿನಂಚಿನ ದೇವದ ಕೆಲಸ ಮಾತ್ರ ನಮ್ಮ ಕೈಡು ಪೊರ್ಲುಡು ಮಲ್ಪಾದು ಕೊರ್ಲಾ ದೇವಿ ಬಂದು ಮನಸ್ಸಿನ ದೇವಿಯ ಪ್ರಾರ್ಥನೆ ಮತ್ತೊಂದು ನಮೋ ದೇವೇ ಮಹಾದೇವೇ ಶಿವಾಯ ಸತತಂ ನಮಃ ನಮಃ ಪ್ರಕೃತಿ ಭದ್ರಾನ್ಯತಾ ಪ್ರಣತಾಸ್ಮದಂ ಮಹಾದೇವಿಯ ನಮೋಷ್ಟ ಪ್ರಾರ್ಥನಾಂ ಸಮರ್ಪಯಾಮಿ. ಅಡೆ ಒಂದು ಸುತ್ತು ತಿರುಗಿದು ನಮಸ್ಕಾರ ಮಾಡ್ತಾರೆ. ಓಂ ಯಾನಿ ಕಾನೇ ಜವಾಬಾನಿ ಜನ್ಮಾಂತರಂ ಕೃತಾನಿ ಚ ತಾನಿ ತಾನೇ ವಿನಶ್ಯಂತೆ ಪ್ರದಕ್ಷಿಣೆ ಪದೇ. महाकाली महालक्ष्मी महासरस्वती श्री दुर्गा परमेश्वरे नमः। वेपुराणोक्तमङ्गलनीराजनं समर्पयामि। छत्राचमलतराजोजर पूजा समर्पयामि। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मनमस्वभावं करोमि यद्यत् सकलं परस्मै नारायण समर्पयामि। वर्तमान व्यावहारिके शुभकृतनाम संस दक्षिणायने तुला उत्तरायण तुलार्के शरद ऋतौ शिशिर ऋतौ फाल्गुणमासे शुक्लपक्षे कृष्णपक्षे चतुर्थ्यां पुण्यतिथौ सोम भार्गवास्त्रकं विषयकाले यजमान शतान भक्ते ओम दुर्गा नमस्कार पूजा कर्मकरणे महाकाली महालक्ष्मी महासरस्वती दुर्गा परमेश्वरी प्रियतां श्री जगदाम्बार्पणमस्तु। पूजा कार्य मध्ये मंत्र तंत्र सर्वन भिक्रोवर्तम नामत्रय पुरुषे अच्युतान महाराज हराय मुरुडा शंकराय नमः। अच्युतान महंताना गोविंदाय नमः। हराय मुरुडा शंकराय नमः। यान्तु देवगणा सर्वे पूजा मानमङ्गलं। इष्टकाम्यार्थसिद्ध्यर्थं आगमनाय यथास्थानं प्रार्थयामि। स्वस्ति पूर्वचरिते गुणविशेषविशिष्टायां शुभपुण्यतिथौ माङ्गल्यमूर्ति श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी दुर्गा परमेश्वरी प्रेरणायां दुर्गा प्रवृत्त्यर्थम् आचारमुखेनाचरित दुर्गा पूजा सम्पूर्ण समृद्ध्यर्थं ब्राह्मणेभ्य फलदानं ब्राह्मणेभ्य फलदानख्यं कर्म करिष्ये। अडिले ಕೈಮಿಗೆ ಮನಸ್ಸಿಡೆ ದೇವಿನಿ ನಿವೇದನೆ ಮಾಡ್ತೇನೆ। ನಮೋ ದೇವಿಯೇ ಮಹಾದೇವಿ ಶಿವಾಯ ಸತತಂ ನಮಃ। ನಮಃ ಪ್ರಕೃತಿಭದ್ರಾನ್ಯತಾ ಪ್ರಣತಾಸ್ಪದಂ ಮಹಾದೇವಿಯೇ ನಮಃ। ಮನೋವಿಷ್ಟ ಪ್ರಾರ್ಥನಾಂ ಸಮರ್ಪಯಾಮಿ। ತಾಂಬೂಲಂ ಶೀಕರಂ ಭದ್ರಂ ಬ್ರಹ್ಮ ವಿಷ್ಣು ಶಿವಾರ್ಪಣಂ ಯಸ್ಮಾದಸ್ಯ ಪ್ರದಾನೆ ಅತಃ ಶಾಂತಿಂ ಪ್ರಯಶ್ಚ ಮೇ। तांबूलं शीकरं भद्रं देवी प्रीतिकरं शुभं तस्मादस्य प्रदानेनतः शान्तिं प्रयच्छ मे। ॐ फलं मनोरथफलं पुत्रपौत्रवर्णं तस्मादस्य प्रदानतः शान्तिं प्रयच्छ मे। कृतस्य कर्मण सम्पूर्णविद्यर्थं फलसहितदक्षिणां प्रतिपादयामि। तांबूलं शीकरं भद्रं देवी प्रीतिकरं शुभं तस्मादस्य प्रदानेनतः शान्तिं प्रयच्छ मे। फलं मनोरथफलं पुत्रपौत्रवर्णं यस्मादस्य प्रदानतः शान्तिं प्रयच्छ मे। हिरण्यगर्भगर्भस्थं हेमबीजं विभावसोऽहम् अनन्तपुण्यप्रदशान्तिं प्रयच्छ मे। फलसहित हिरण्यदानेन महादेवसुप्रीतिं कामयमानं तुभ्यमहं सम्प्रतनमः। महादेवसुप्रीतोश्च ते भवन्तो ब्रुवन्तो महादेवसुप्रीतोऽस्तु। ताम्बूलं शीकरं भद्रं देवी प्रीतिकरं शुभं यस्मादस्य प्रदानेनतः शान्तिं प्रयच्छ मे। हिरण्यगर्भगर्भस्थं हेमबीजं विभावसोऽहं प्रयच्छमाचरितां दुर्गापूजां सम्पूर्णफलसिद्ध्यर्थम् इमां दक्षिणां प्रतिपादयामि। इष्टार्थिरस्तो पूर्णानुग्रह प्राप्तिरस्तु। त्वया निमित्तेन मया कृतेन अनेन पुण्येन सुपुण्यवान् भव। त्वया निमित्तेन मया कृतेन अनेन पुण्येन सुपुण्यवान् भव। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मनमस्वभावं ब्रह्मार्पणं। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मनमस्वभावं करोमि यज्ञस्य सकलं परस्मै नारायण समर्पयामि। मुटंदुकुले मनसि देवी निलेकमस्तने वर्तमाने व्यवहारिके शुभकृतनाम संसुतराणि कुंभे शिष्यवं उत्तराणि कुंभेरके शिशिरऋतौ फाल्गुणमासे कृष्णपक्षे चतुर्थ्यां पुण्यतिथौ भार्गवासरे काले आचारमुखेनाचरितां दुर्गा नमस्कार पूजा कर्मकरणे भगवती माङ्गल्यमूर्तिषि महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी दुर्गा परमेश्वरी देविನ ಪಾದ ನೆನೆದು ಮಾತನೆ ಕಬುಡ್ಲೆ ಶ್ರೀ ಜಗದಾಂಬಾರ್ಪಣಮಸ್ತು। ಓಂ ನಮೋ ದೇವಿಯೇ ಮಹಾದೇವಿ ಶಿವಾಯ ಸತತಂ ನಮಃ। ನಮಃ ಪ್ರಕೃತಿಭದ್ರಾಯ ನಿಯತಾ ಪ್ರಣತಾಸ್ಪದಾಂ ಯಾ ದೇವಿ ಸರ್ವಭೂತೇಷು ಮಾತೃರೂಪೇಣ ಸಂಸ್ಥಿತಾ ನಮಸ್ತಸ್ಯೈ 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 ನಮೋ ನಮಃ। ಮಹಾದೇವ್ಯಾಯ ಅನುಗ್ರಹ ಪ್ರಾಪ್ತಿರಸ್ತು। ಒಂದು ಕೋಟಿ ಸೊಲ್ಯೂಷನ್ ಎರಡು ಕಣ್ಣು ಒಟ್ಟಾದ ಬರದ ಕಿವಿಯುದನ್ನೇ ನಿಮಗೆ ಅಮ್ಮ ಕೊಡಲೆ ಮೇಕೆ ಕೊಡಲೆ ಒಂದು ಯಜಮಾನ ಕುಲ್ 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 केशवाय स्वाहा केशवाय स्वाहा नरसति नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः। पद्मनाभाय दामोदरं ಕೈಡಿತ ಅಂದರೆ ಬೆಂದೆಪ್ಪಲೆ ಅದನ್ನು ಗಂಟುಂಡು ಈ ಚಾತಿನ ಹಾಕಬಾರ್ದು। ನಮಸ್ಕಾರ ಮತ್ತು ಭಿನ್ನರಿಗಳು ಮತ್ತೆ ಪಾತ್ಯ ಬನ್ನಿ ಸಸ್ಯನ नमो देवी महादेवी शिवाय सततं नमः। नमः प्रकृतिभद्राणि प्रणतास्पदां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते। अकालमृत्युमथनं सर्वव्याधिनिवारणं सर्वदुरितोषं देवी पादोदकं शुभं शरीरे जर्जित अकालमृत्युमथनं सर्वव्याधिनिवारणं सर्वदुरितोषं देवी पादोदकं शुभं शरीरे जर्जरे भूते व्याधिग्रस्ते कलेवरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिमहादेव्याय अनुग्रहः प्राप्तिरस्तु। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। ಆಡು ಸ್ವಾಮಿ ಇದ್ದಾರ ದೇವಿನ ಅನುಗ್ರಹದ ಮೇಲ್ಕಾಲೋದಿಲ್ಲ ಮಸ್ತ್ ಸಮಾಜ ಸೇವೆ ಯೋಗ ಭಾಗಿ ದೇವ ಅನುಗ್ರಹ ಮಾಡ್ಕೊಡ್ದು ದೇಹಕ್ಕೆ ಆರೋಗ್ಯನೇ ಮನಸ್ಸಿನ ನೆಮ್ಮದಿ ಮಾತ ದೇವ ಅನುಗ್ರಹ ಮಾಡ್ಕೊಡ್ದು ಇಲ್ಲ ಇಷ್ಟಾರ್ಥ ಮಾತ ಆ ಜಗನ್ಮಾತ ಅನುಗ್ರಹ ಮತ್ತು ಕೊರ್ಲ ದೇವಿ ಬಂದು ಆ ದೇಡ ಪ್ರಾರ್ಥನೆ ಕೊಡ್ಕೊಂಡು ಅಂತೇಳಿ ದೇವಿನ ಪ್ರಸಾದ ಇಷ್ಟಾರ್ಥ ದೇವಿ ಅನುಗ್ರಹ ಬಲಿ ಬಿನ್ನೆಲ್ಲ ಸ್ಮೃತಿ ಇರ್ತದೆ ಇಲ್ಲ ರಕ್ತ ಪಕ್ಕ ಬರ್ತಲ್ಲ ಬಲೆ ತೀರ್ಥ ಬಲೆ ತೀರ್ಥ ಕೂಡ. पेपर है, पेपर है, पेपर पेपर। ಉನ್ನತವಾದ Thank you. Bir bakayım damma var arkadaşlar. Allah kendisine kayıtlar. ಶಾಸ್ತ್ರಗಳು ಪನನ್ನ ಪ್ರಕಾರವಾದಂಥ ಕರ್ಮಾಂಗಗಳು ಶ್ರದ್ಧೆ ಇಜ್ಜಂದೆ ಅಂಚನೆ ಅನ್ನದಾನ ಸೇವೆ ಇಜ್ಜಂದನಂಚಿನ ಕರ್ಮಾಂಗಗಳು ಒಂದು ಬರ್ತದೆ. ಅವು ದೇವರನ್ನ ಚಿತ್ತ ಪ್ರಾಪ್ತಿಯ ನಮ್ಮ ಕರ್ಮಾಂಗ ವಿಚಾರಣೆ ಕೊಡಿ ಪೂರ್ವಕವಾದ ಭಕ್ತಿ ಬಿಡುದು ದೇವರನ್ನು ಉಳಿಸಲು ಸಾಧ್ಯ ಒಂದು ಸಾಧಿ ಮಂಡಲ ಮಾತ್ರ ಆಯ್ತಾ. ತಾಸೊಂದು ಸಮಯ ಚಿತ್ತಪ್ರಾಪ್ತಿಯ ಭಕ್ತಿ ಮಾತ್ರ ಅಮ್ಮ ಪಂಡ ದೇವರನ್ನು ಪಂಡ ಉದಾಹರಣೆ ಜೋಕುಲ ಅಮ್ಮನ ಪದವನ್ನು ಸಾಧಿ ಕಡಪಡ ಜೋಕುಲಿಗೆ ಎದುರು ಸಾಮಾನ್ಯ ಅಮ್ಮ ಕೈ ಬಿಟ್ಟು ಅವೇ ಅಮ್ಮ ಬಾಲ್ಯದ ಕೈಯನ್ನು ತಗೊಂಡಾಗ ಎಂಚಿನ ಒಂಜಿ ಆಲಿದ ಆಪತ್ತು ಬರ್ತದಲ್ಲ ಆಗ ಬಾಲ್ಯನ ಸಂರಕ್ಷಣೆ ಮಾಡ್ತಾರೆ. ಅದನ್ನೆಲ್ಲ ಐಕ್ಯ ಮಾಡ್ತೀನಿ ಅಮ್ಮ ಹೃದಯ ಪ್ರತಿ ಸತಿ ಪ್ರತಿ ವಿಚಾರ ಪ್ರಥಮವಾದ ನಮ್ಮ ಕಿತ್ತು ಬಂದಾಗ ಬಂತು ಅಮ್ಮ ಮಾತ್ರ ದೇವಿನ ನಮ್ಮ ಎಂಚ ಆರಾಧನೆ ಮಾಡ್ಕೊಂಡು ಅಮ್ಮ ಪಡ್ಕೊಂಡು ಒಂದೆಟ್ಟು ರೀತಿಡ ಆರಾಧನೆ ಮಾಡ್ಕೊಂಡು ನಮ್ಮ ಸವಿ ನಮಸ್ತಸ್ತೆ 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 ಮಾತೃರೂಪೇಣ ಸಂಸ್ಥಿತ ಅದೇ ಅಮ್ಮನ ರೀತಿ ರೀತಿ ಮಾತ್ರ ಅದು ನಮ್ಮ ಜೋಕ್ಲೆ ಪ್ರಾರ್ಥನೆ ನಮ್ಮ ಸಾಮಾನ್ಯವಾದ ಎಂತ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ತಾರೆ 10 ಕಾಸು ಅದನ್ನ ಕೆಲಸದ ಪೂರ ಈಗ ದಯನ ಪ್ರಾಪ್ತಿ ಮಾಡಿಕೊಳ್ಳ ಮಾನಸಿಕವಾದ ನೆಮ್ಮದಿ ಕೊಡಲ ಮಾತ್ರ ನಮ್ಮ ಪ್ರಾರ್ಥನೆ. ಅಂಡ ಈ ಎನ್ನೊಟ್ಟಿಗೆ ನಮ್ಮ ಪ್ರಾರ್ಥನೆ. ನಮ್ಮ ಪ್ರಾರ್ಥನೆ ಮಂತ್ರ ಈ ಎನ್ನ ಬೆರಿ ಸಹಾಯವಾದ ಉಂಟು ಎಂಕ ಕಷ್ಟ ಕೊಡಲ್ಲ ಕಷ್ಟ ಸಹಿಸುವ ಶಕ್ತಿ ಇಲ್ಲ ಕೊಡಲ್ಲ ಅಂತ ಬಂದಂತ ಆಳು ನನ್ನ ಬೆರಿ ಬೆರಿ ಸಹಾಯವಾದ ಇಂಥ ಎಂಚಿನ ಕಷ್ಟನ ಎದುರಿಸುವ ಶಕ್ತಿ ಸಾಮರ್ಥ್ಯ ನಮ್ಗೆ ಪ್ರಾಪ್ತಿ ಆಗ್ತದೆ. ಅಪನಗ ಆಳಿನ ಆರಾಧನೆ ಮಲ್ಪನ ಯೋಗಲ ನಮ್ಗೆ ಪ್ರಾಪ್ತಿ ಆಗ್ತದೆ. ಆಳನ ಆ ಏತ ಇಲ್ಲದ ನಮ್ಮ ಅತಿಥಿ ಸತ್ಕಾರ ದೇವತಾ ಕರ್ಮ ಮತ್ತು ಮರ್ಪಣ ಆತನಿಗೆ ಪುಣ್ಯ ಪ್ರಾಪ್ತಿ ಆಗ್ತದೆ. ನಮ್ಮ ಬ್ಯಾಂಕಿನ ದುಡ್ಡು ಪಾಡದು ಅವರಿಗೆ ವರ್ಷ ವರ್ಷ ಬಡ್ಡಿ ಬರಲಿ ನಮ್ಮ ಆ ಬಡ್ಡಿ ನಿಂಚಕೊಂಡ ಆ ಕಾಸನ್ನು ದೆತ್ತನ್ನ ನನಗೆ ಬಡ್ಡಿ ಬರಲಿ ಆ ಬಡ್ಡಿ ಬರುವುದು ನಮ್ಮ ಕಾಸು ಪಾಡು ಕಾಸು ಪಾಡನೆ ನಿಂಚ ದೇವತಾ ಕೆಲಸ ಮತ್ತೊಂದು ಬರುವುದು ದೇವತಾ ಕೆಲಸ ಮತ್ತೊಂದು ಪುಣ್ಯ ಪಡ್ಕೊಂಡು ವ್ಯಕ್ತಿಯಾದ ಪರಿವರ್ತನೆ ಆಗ್ತದೆ. ನಮ್ಮ ಇಲ್ಲಿಗೆ ಪಿರೊಂಜಿ ಪಾತ್ರ ಭಗವಾನ ಅಂತ ಭವನ ಅಂತ ಪನ್ನಂಡ ಭಗವಂತೆ ವಾಸ ಮಾಡ್ಕೊಂಡ ಇಲ್ಲಿಗೆ ಭಗವಂತ ಒಂದು ಭವನ ಭಗವಂತೆ ಹೂವಿನ ವಾಸ ಮಾಡಬೇಕು ಭಗವದ್ಗೀತೆಯ ಪಾರಾಯಣ ಭಗವತ್ ಸಂಕೀರ್ತನೆ ಅಂಚನೆ ಭಜನೆಲು ಕೂಡ ಆ ಒಂದು ಕೂಡ ಆ ಇಲ್ಲದ ಭಗವಂತನ ಒಂದು ಸಾನ್ನಿಧ್ಯ ಸಂಪನ್ನ ನಿತ್ಯ ನಿರಂತರವಾಗಿ ಅಂಚನೆ ಆ ಇಲ್ಲದ ಅಧಿಕ ಸತ್ಕಾರ ಅಂಚನೆ ಅನ್ನದಾನ ಸೇವೆ ಕೂಡ ಆ ಇಲ್ಲದ ನಿತ್ಯ ನಿರಂತರವಾದ ಮುಷ್ಟಾನ್ನ ಭೋಜನ ಅಂಚನೆ ಅಷ್ಟ ಐಶ್ವರ್ಯ ತುಂಬೊಂದಿಕೊಂಡು ದಯನ ದಾನವೇ ಮಹಾದಾನ ಅನ್ನದಾನ ಒವ್ವೇ ದಾನಡು ಮಂತ್ಲೆ ಕಿಂಚಿತ್ತಾಡಲು ಲೋಕ ಮನುಷ್ಯನಿಗೆ ಆಯ್ತೊಂಜಿ ತೃಪ್ತಿಯಿಂದ ಪಟ್ಟಣ ಪ್ರಾಪ್ತಿಯಾಗುವುದು. ಮನಸ್ಸು ಮನುಷ್ಯನ ಮನಸ್ಸು ಅಂಚಾರ ಅಂಡ ಅನ್ನದಾನ ಸೇವೆ ಮಾಡ್ತಾರೆ ನೆಂಚ ಅಂತ ಬಂದ ಒಂಜಿ ಮನುಷ್ಯಗೆ ಏತು ಮನಸ್ಸು ಮಾಡ್ತಾರೆ ಸಾಧ್ಯತೆ ಉಂಟು ಆತ ಮಾತ್ರ ಆಯನ ಬಂದು ಐದು ಸ್ವಲ್ಪ ಒತ್ತಾಯ ಅಂತ ಪಾಂಡಲ್ಲ ಆಯ್ ಕೊಡ್ಚಿ ಆಯ್ ಮನಸ್ಸು ಆಗುವ ಕೊಂಚ ಮಾತ್ರ ಬಂದ ಅನ್ನದಾತ ಸುಖೀ ಭವ ಅಂತ ಮನಪೂರ್ವಕವಾದ ಕಲ್ಮಶ ಇಜ್ಜಂಡೆ ಪಡ್ಕೊಂಡಿನ ಅವನ ಅವು ಇಜ್ಜ ಬಂದ ಏಪ ಆ ಪಾತ್ಯ ಪಡ್ಪೆನ ಅವು ಸಾಕ್ಷಾತ್ ದೇವೇ ಪಡ್ಕೊಂಡಿನ ಪಾತ್ಯ ಅಂತ ಕೋಡಿದ್ದು ಇನಿ ಮುಟ ಇನ್ನಿಲ್ಲ ಎಲ್ಲೆ ಎಲ್ಲ ಯಾವ ಕರ್ಮಾಸವು ಪೂರ ಅನ್ನದಾನ ಸೇವೆ ನಮ್ಮ ಕೈ ಕಾವನ್ನು ಅವನ ದೇವತಾ ಒಂದು ಪ್ರಾಪ್ತಿಯನ್ನು ಮಾಡ್ಕೊಂಡು ಇಟ್ಟು ನಮ್ಮ ದೊಡ್ಡ ಪಾತ್ಯ ಏನು ಪಂಡ ನಮ್ಮ ಕರ್ಮ ಲೋಕ ಸಂಕಲ್ಪ ಮತ್ತು ಬರ್ತಾನೆ ಆ ಸಂಕಲ್ಪ ಮಾತಿನ ಪ್ರಕಾರವಾದ ಕರ್ಮವನ್ನು ನಾವು ಮಾಡ್ತೀವಿ ನಿರ್ವಿಘ್ನವಾದ ಒಂದು ಸಮಯ ಸಂದರ್ಭವಾದ ಸಮಯ ಸರಿಯಾದ ಒಂದು ಪ್ರಾಪ್ತಿಯ ಆಶೀರ್ವಾದ ಗುರು ಹಿರಿಯ ದೈವ ಆಶೀರ್ವಾದ ಇದ್ದರೆ ಮಾತ್ರ ಸಾಧ್ಯ ಅಂತ ಇನಿ ನಮ್ಮ ದುಡ್ಡಿನ ಆರಾಧನೆ ನಮ್ಗೆ ನಮ್ಮ ತರವಾಡಿದ ಇಲ್ಲಗಟ್ಟೆ ಕುಟುಂಬದ ಮಾತೆರೆಗಳ ಎಡ್ಡೆ ಮಣ್ಣು ಉದ್ದೇಶ ಮಂತ್ರಂಚನ ಕರ್ಮಾಂಗದ ಪುಣ್ಯವಾಗದ ಅದೊಂದು ಅವು ಮತ್ತೊಂದು ಅಧಿಕಾರ ಹೆಚ್ಚಿಗೆ ಎಂಕ್ಲೆ ಇಂಚ ಏಕದೇಶ ಇಂಚ ಉಂಟು ಅಂತ್ಯಂತ ಕರ್ಮಾಂಗ ಆ ಕರ್ಮಾಂಗ ಮಂತ್ರ ಪುಣ್ಯವಾಗದೆ ದುಡ್ಡು ಪ್ರಸಾದ ಕೂತುಡು ಕೂತ್ಕೊಳ್ಳೋದು ಅಂಚ ಇಲ್ಲಿ ಬದುಕುದು ಮಲ್ದು ಬಯ್ಯಮಕ ಮಾತ್ರ ಕರ್ಮಾಂಗದ ಪುಣ್ಯವಾಗದ ಉಂಟ ಅವು ಪೂರ ನಿಲ್ಲೆ ನಿಲ್ಲೆ ಕುಟುಂಬದಲ್ಲಿ ಪ್ರಾಪ್ತಿಯಾಗಲು ಈ ಇಲ್ಲ ನಿತ್ಯ ನಿರಂತರವಾದ ಅತಿಥಿ ಸತ್ಕಾರ ಆ ಒಂದು ದೇವತಾ ಕಾರ್ಯ ಅಂಚನೆ ಮನ್ಪುಣಂಚಿನ ಉದ್ಯೋಗದ ಶ್ರೇಯಸ್ಸು ಮಾನಸಿಕವಾದ ನೆಮ್ಮದಿ ಶರೀರದ ಕೂಡ ಅಪನಂಚಿನ ಆರೋಗ್ಯ ಪೂರ ಪ್ರಾಪ್ತಿ ಮತ್ತು ದೇವತಾ ಆರಾಧನೆ ಮತ್ತೊಂದು ಬರ್ತಂತ ದೇವನ ಕೈ ಮುಟ್ಟು ಜನಿಗೆ ಮಾಡ್ತಾನೆ ಸತ್ಯದ ಪಾತ್ರ ದೇವ ನಡಪಾದ ಕೊರಡಲು ಪಡೆದ ಪ್ರಾರ್ಥನೆ ಸತ್ಯ ದೈವತಾ ಪ್ರಾಪ್ತಿ ಸುಮಾರು ಸಂಕಲ್ಪದ ಸಿದ್ಧ. ಗಣೇಶನ ಆ ದೀಪ ಎಲ್ಲ ಎಲ್ಲ ದೀಪ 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 ದೀಪ. ಅನದ ಗಣೇಶಣ್ಣ ಮೂಲುಂಟು ಬಲೆ ಏನ ಯಜಮಾನಿ ಮಿತ್ತು ಬೇಡ ಅಮ್ಮ ಅಮ್ಮ ಅಲ್ಲ ಅಮ್ಮ ಮಾನಸಿಕ ಶಾರೀರಿಕವಾಗಿ ಶ್ರೇಯಸ್ಸನ್ನು ಅಲ್ಲ Thank you. Hadi. ಪೋರಿ ಸುತ್ತ.